मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमसूत्रं वर्तते अतो गुणे इति। अतो गुणे इति सूत्रं वर्तते। इदानीं यद्यपि रामशब्दवाच्यस्य अर्थस्य बहुत्वविवक्षायां जस् प्रत्यये सति रामशब्दवाच्यस्य अर्थस्य बहुत्वविवक्षायां जस् प्रत्यये सति तदा राम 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 जस् इति प्रयोगे प्राप्ते सरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण राम जस् इति दशा प्राप्यते। तत्र राम जस् इत्यवस्थायां जस् इत्यत्र विद्यमान जकारस्य चुटु इति सूत्रेण इत्संज्ञायां सत्यां तस्य लोपः इति लोपे च लोपे सति एवं तत्र जस् इत्यत्र विद्यमान सकारस्यापि हलन्त्यम् इति सूत्रेण इत्संज्ञायां प्राप्तायां सत्यां न विभक्तौ तुस्माः विभक्तिस्ताः तवर्गसमाः न इतः इति व्याख्यानं कृतवन्तः। अतः सकारस्य इत्संज्ञा न भवति। तथा च राम अस् इति वर्तते। राम अस् इत्यवस्थायां अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण सवर्णदीर्घे प्राप्ते तं बाधित्वा पररूपं प्रसज्यते इति वदति। तद्विधायकं सूत्रम् अधुना व्याख्यायते अतो गुणे इति। अतो गुणे इति अतः गुणे इति द्विपदात्मकं सूत्रं वर्तते। इदं विधिसूत्रं वर्तते। अनेन पररूपं विधीयते। अतः गुणे इति पदच्छेदः। अतः इति पंचमी विभक्तिः वर्तते। अत्र येङि पररूपम् इत्यतः पररूपम् इति अनुवर्तते। एवमेव उस्यपदान्तात् इति सूत्रात् अपदान्तात् इत्यनुवर्तते। उस्यपदान्तादिति सूत्रात् अपदान्तादित्यनुवर्तते। एवमेव एकपूर्वपरयोः इति अधिकारसूत्रम् अत्रापि अधिक्रियते। तथा च अपदान्तात् अतः इत्यस्य अपदान्तात् इति अतः इत्यस्य विशेषणं भवति। तथा च सूत्रार्थः एवं भवति अपदान्तात् अकारात् गुणे परतः। गुणे परतः इत्युक्ते गुणसंज्ञकवर्णे परतः इत्यर्थः। गुणे इत्युक्ते गुणसंज्ञकवर्णे परतः। तथा च अपदान्तात् अकारात् गुणे परतः गुणसंज्ञकवर्णे परतः पूर्वपरयोः स्थाने पररूपम् एकादेशः स्यात् इति सूत्रार्थः सम्पद्यते। तथा च एवं सूत्रार्थे सति प्रकृते तावत् राम अस् इत्यवस्थायां तत्र राम इत्यत्र मकारोत्तर अकारः अपदान्त अकारः वर्तते। तस्मात् परे तावत् गुणसंज्ञकवर्णः अस् इत्यत्र अकारः वर्तते। तथा च तत्र अनयोः वर्णयोः तावत् पररूपम् अतो गुणे सूत्रेण पररूपं भवति इति प्राप्तं। तथा च पररूपे सति अर्थात् तत्र सवर्णदीर्घः अपि प्राप्तः वर्तते। अकस्सवर्णे दीर्घः इति। तथा च किं सूत्रं तत्र प्रवर्तते? अतो गुणे इति पररूपं प्रवर्तते उत अकस्सवर्णे दीर्घः इति दीर्घः प्रवर्तते इति प्रश्ने एवं समाधानं भवति। पश्यतु, तत्र एवं क्रमः वर्तते। अष्टाध्याय्यां षष्ठे अध्याये प्रथमे पादे सप्तनवतितमं सूत्रं वर्तते अतो गुणे इति सूत्रम्।
अनन्तरं त्रीणि सूत्राणि तदनन्तरं वर्तते सूत्रम् अकस्सवर्णे दीर्घः इति सूत्रं वर्तते तदनन्तरसूत्रं वर्तते प्रथमयोः पूर्वसवर्णः इति सूत्रं वर्तते इति क्रमः वर्तते तत्र राम अस् इति स्थिते अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घे प्राप्ते अतो गुणे इति सूत्रेण अपवादभूतं पररूपं विहितम् अत्र अतो गुणे अकस्सवर्णे दीर्घः इत्यनयोः मध्ये यद्यपि परत्वात् विप्रतिषेधे परं कार्यम् इत्युक्तत्वात् परत्वात् अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः भवतु इति चेत् परात् अपि अपवादस्य बलीयस्त्वात् कुतः परनित्य अन्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति पूर्वमेव परिभाषा आगता वर्तते तथा च अपवादः अपवादसूत्रं प्रबलं भवति बलीयस्त्वात् अतो गुणे इति सूत्रेण तत्र किं भवति पररूपमेव भवति कुतः तत्र अपवाद इत्युक्ते अपवादस्य लक्षणं तावत् पूर्वमेव व्याख्यानं कृतवान् अहम् अपवादः नाम येन न प्राप्ते यो विधिरारभ्यते सतस्य अपवादः यदि सर्वत्रापि इदानीम् उदाहरणार्थं भवन्ति इति रूपं भवति तत्र भव अन्ति इत्यस्ति भव अन्ति इत्यवस्थायां तत्रापि सवर्णदीर्घस्य अवकाशः विद्यते अकस्सवर्णे इति तथा च अकस्सवर्णे इति सवर्णदीर्घस्य अवकाशः विद्यते इति कृत्वा तत्रापि इदमेव सूत्रम् अर्थात् अकस्सवर्णे इत्येव सूत्रं प्रवर्तते चेत् तर्हि अतो गुणे इत्यस्य अवकाशः एव न स्यात् अतः तत्र अपवादः भवति निरवकाशत्वाद् अपवादः भवति तथा च स्वविषये सर्वत्रापि तत् प्रवर्तते चेत् तत्र अपवादसूत्रः अपवादसूत्रं भवति तथा च अतो गुणे इति तत्र पररूपम् आगत्य भवन्ति इति रूपं सिद्ध्यति तद्वत् अत्रापि किं भवति इत्युक्ते राम अस् इत्यवस्थायां तावत् सवर्णदीर्घे प्राप्ते सति अनेनैव सूत्रेण अतो गुणे इति सूत्रेण पररूपम् आगत्य रामस् इति भवति इत्युक्ते तत्र वदति भोः प्रथमयोः पूर्वसवर्णः इति सूत्रमेव परत्वात् प्रवर्तते अत्र इति भोः अतो गुणे इति सूत्रं यथा सवर्णदीर्घस्य अर्थात् अकस्सवर्णे दीर्घः इति सूत्रस्य अपवादसूत्रं भवति तद्वत् प्रथमयोः पूर्वसवर्णः इति सूत्रेण प्राप्तस्य पूर्वसवर्णदीर्घस्य अपि अपवादः भवतु नाम इति चेत् तत्र एवं समाधानं भवति भोः अतो गुणे इति सूत्रं प्रथमयोः पूर्वसवर्णः इत्यस्य अपवादः न भवति किन्तु अकस्सवर्णे दीर्घः इत्यस्यैव अपवादसूत्रं भवति किमर्थं भोः तस्यापि अपवाद यथा अकस्सवर्णे इत्यस्य अपवादः भवति तद्वत् तस्यापि अर्थात् पूर्वसवर्णदीर्घस्यापि अपवादः स्यात् खलु इति चेत् तत्र काचन परिभाषा वर्तते पूर्वमेव आगता इयं परिभाषा यत्र एत्येदत्यूट्सु इत्यत्र अवैः इति रूप अवैः इत्यसाधुः असाधु इति तत्र वदति खलु तत्रैव आगता पुनः अत्र स्मर्यते पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति अर्थात् उत्सर्गापेक्षया पठितम् अपवादसूत्रं स्व अव्यवहित उत्तरम् उत्सर्गसूत्रमेव बाधते व्यवहित उत्सर्गसूत्रं तु न बाधते इति अर्थात् अत्र सूत्रक्रमः एवं वर्तते तत्र प्रकृते तावत् अतो गुणे इति अपवादसूत्रं वर्तते तच्च सोत्तरवर्तिनः सोत्तरवर्तिसूत्रं नाम प्रथमं किं वर्तते अतो गुणे इति अष्टाध्याय्यां षष्ठे अध्याये प्रथमे पादे सप्तनवतितमं सूत्रं वर्तते अनन्तरं त्रीणि सूत्राणि सवर्णदीर्घ अकस्सवर्णे दीर्घः इति सूत्रं वर्तते तदनन्तरं सूत्रं वर्तते प्रथमयोः पूर्वसवर्णः इति एवं क्रमे सति तत्र
इदं सूत्रम् अतो गुणे इति सूत्रं स्वोत्तरवर्ती सवर्णदीर्घस्यैव पुरस्तादपवादाः अतो गुणे इति अपवादाः अनन्तरान् विधीन् अकस्सवर्णे दीर्घः इति विधीन् बाधन्ते नोत्तरान् तदुत्तरवर्ती अर्थात् प्रथमयोः पूर्वसवर्णः इति सूत्रस्य बाधकं न भवति अतः एवञ्च अतो गुणे इत्यनेन प्राप्तं पररूपं बाधित्वा परसूत्रत्वात् प्रथमयोः पूर्वसवर्णः इति परसूत्रत्वात् परत्वात् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः एव भवति तथा च रामास् इति भवति राम अस् इत्यवस्थायां रामास् इति रूपं भवति रामास् इत्यवस्थायां तत्र ससजुषोरुः इति सूत्रेण ऋत्वं भवति ऋत्वे सति रामार् इति भवति रामार् इत्यवस्थायां खरवसानयोः विसर्जनीयः इति रकारस्य अर्थात् रेफस्य विसर्गे सति रामाः इति रूपं सिद्ध्यति इत्यर्थः अवगतं खलु एवञ्च एवं भवति अनन्तरं तावत् एकवचनं सम्बुद्धिः इति खलु सूत्रम् एकवचनं सम्बुद्धिः इदमपि सूत्रम् अत्र इदं संज्ञाविधायकं सूत्रं वर्तते एकवचनं सम्बुद्धिः इति द्विपदात्मकं सूत्रं वर्तते अत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रात् प्रथमा इत्यनुवर्तते इति सूत्रात् प्रथमा इत्यनुवर्तते अनन्तरं तत्र संबोधने च इति सूत्रात् संबोधने इत्यप्यनुवर्तते संबोधने इत्यपि अनुवर्तते संबोधने च इति किञ्चित् सूत्रं वर्तते तस्मात् संबोधने इत्यप्यनुवर्तते अत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रात् प्रथमा इत्यनुवर्तते प्रथमा इत्यस्य षष्ट्यन्ततया विपरिणामः क्रियते तथा च प्रथमायाः इति लभ्यते संबोधने च इति सूत्रात् संबोधने इत्यनुवर्तते तथा च संबोधनं नाम तत्रैव कारकप्रकरणे आगच्छति अभिमुखीकरणम् इति यस्य कस्यापि अर्थात् यस्याः कस्याः अपि व्यक्तेः यदि सम्भाषणं कर्तव्यं चेत् तस्य अभिमुखीकरणं कृत्वा तस्य सम्भाषणं तेन साकं सम्भाषणं क्रियते तथा च तत्र अभिमुखीकरणम् एव सम्बोधनं भवति तथा च एवं सूत्रार्थः सम्पद्यते इदानीं संबोधने प्रथमायाः एकवचनं सम्बुद्धिसंज्ञं स्यात् इति सूत्रार्थः तथा च संबोधने नाम संबोधनप्रथमाविभक्तिः इति तस्य नामान्तरमपि वर्तते तथा च संबोधने प्रथमायाः एकवचने हे राम इति रूपं सिद्ध्यति तत्र सु इति प्रत्ययस्य इत्संज्ञा एवं लोपश्च साधनार्थम् इदं संबुद्धि इति संज्ञम् अपेक्षितं तदर्थं संबुद्धि संज्ञं विदत्ते अत्र तथा च अनेन सूत्रेण संबुद्धि इति संज्ञा भवति अर्थात् इदानीं हे राम इत्यस्ति हे राम इत्यत्र राम सु इत्यवस्थायां सु इत्यस्य तावत् किं वर्तते संबुद्धि इति संज्ञा वर्तते अर्थात् संबोधने प्रथमायाः प्रथमाविभक्तेः इत्यर्थः प्रथमाविभक्तेः प्रत्ययस्य संबुद्धि इति संज्ञा भवति तथा च संबुद्धि इति संज्ञायां सत्याम् इदं सूत्रम् आरभते येङ् ह्रस्वात् संबुद्धेः इति येङ् ह्रस्वात् संबुद्धेः इति अत्र किञ्चित् व्याख्यानं वर्तते अत्र येङ् ह्रस्वात् संबुद्धेः इति सूत्रे तावत् तत् श्वः व्याख्यानं कुर्मः अद्य किञ्चित् चिन्तनं वदतु भवतु तर्हि रात्रौ मिलामः वा भवतु तपस्वाध्याय शुश्रूषा भवतु अलम्